वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. आगच्छन्तु. किमर्थं विलम्बेन आगतवान्? महोदय, अद्य मम गृहे माता पिता विवादः कोलाहलमस्ति. अस्तु, परन्तु विवादेन च तव विद्यालयस्य आगमनेन सह कः सम्बन्धः? महोदय, मम एकपादुका मम पिता हस्ते आसीत्, द्वितीयपादुका मम माता हस्ते. अस्तु अस्तु, तत्कारणतः विलम्बः जातः. इदानीं तव पादुकौ गुप्तेषु स्थलेषु स्थाप्स्यते. तर्हि विद्यालयं समये आगन्तुं शक्नोति. सम्यक् वा? अस्तु. उपविशतु. अद्य सामान्यज्ञानं प्रश्नाः पृच्छामि. उत्तरं दातुं हस्तः उन्नयन्तु. अस्तु. भो छात्राः, अस्यां पृथिव्यां कति देशाः सन्ति? महोदय, एकः देशः एव अस्ति, अस्माकं मम भारतदेशः. झटिति उक्तवती, किन्तु आस्ट्रेलिया, आफ्रिका, फ्रान्स्, न्यूजीलेण्ड् इत्यादयः के? ते तु विदेशाः, न तु देशाः. इदानीम् अहं केचन भाषाविषये प्रश्नाः पृच्छामि. अहं धूम्रपानं पिबामि इति वाक्यस्य भविष्यत्कालरूपं किम्? महोदय, केन्सर् व्याधिः भविष्यति. अहम् अन्यप्रश्नः, अहं मधुरं खादामि इत्यस्य भविष्यत्कालरूपं किम्? महोदय, तस्य उदरे शस्त्रव्याधिः भविष्यति. व्याधय सम्बन्धे अधिकं ज्ञानमस्ति. बहु ज्ञानमस्ति. काजल्, नमस्ते. अहं वाक्यद्वयं वदामि, तयोः मध्ये कः भेदः इति वदतु. चिन्तनं कृत्वा वदतु. प्रथमं वाक्यं, सः पात्राणि प्रक्षालितवान्. द्वितीयं वाक्यं, तेन पात्राणि प्रक्षालितव्यानि आसन्. महोदय, प्रथमवाक्ये कर्ता ब्रह्मचारी अस्ति, द्वितीयवाक्ये कर्ता विवाहितः अस्ति. बहु लौकिकज्ञानमस्ति. मूर्तिः ह्रस्वः, कीर्तिः दीर्घः. अन्यप्रश्नः, गोः गोपालयोर्मध्ये कः भेदः? महोदय, गौः शुद्धं दुग्धं ददाति, गोपालः जलमिश्रितं ददाति. सत्यं सत्यं. वातावरणविषये वयं पूर्वं दृष्टवन्तः, अतः समीचीनम् उत्तरम् अपेक्षा करोमि. भो छात्राः, कति ऋतवः सन्ति? महोदय, षट् ऋतवः सन्ति. तेषां नामानि
ग्रीष्मः माता पिता पितृव्यः शिशिरः वसन्तः च। किं सर्वम् अशुद्धम्? क्षम्यतां महोदये, मम मातुः नाम वर्षा, मम पितुः नाम शरत्, अपि च पितृव्यः नाम हेमन्तः, अतः तेषां नामानि न उक्तवती। विचित्रछात्राः विचित्रछात्राः। मनीषा, कुत्रापि किञ्चन अभिनन्दनीयं कार्यं कृतं वा? आम् कृतम्। कीदृशं कार्यम्? एकदा एकः वृद्धः मन्दं मन्दं गृहं गच्छन् आसीत्। तदा मया वृद्धस्य पृष्ठतः शुनकः त्यक्तः। तदा सः शीघ्रम् एव गृहं प्राप्नोति। एतत् सत्कार्यं वा? सत्कार्यं वा? अहं किं करोमि? मूर्खाः छात्राः, विचित्रछात्राः। भूगोलविज्ञानज्ञानं नास्ति, सत्कार्यं कथं करणीयं न जानन्ति, भाषाविषये किमपि न जानन्ति। अहम् एकम् अतिसरलं प्रश्नं पृच्छामि। पूर्वस्य पाठस्य किमपि ज्ञानं न आवश्यकम्। यदि भगवान् तव समीपे साक्षात् आगत्वा वरं पृच्छ इति वदेत्, तर्हि भवान् किं वृणुयात्? अहं सुन्दरवदनं प्रार्थयामि। अहं लाटरी विजेतुम् इच्छामि। अहं सुपतिं याचयामि। अहं चिन्तयामि मां सुपत्नीं वरिष्यामि। अहम् iPhone 16 इच्छामि। अहं लैम्बोर्गिनी इच्छामि। अरे मूर्खाः! यदि भगवान् मम समीपे आगत्य वरं पृच्छ इति वदेत्, तर्हि अहं विद्यां वृणोमि। तत्र किम् आश्चर्यं? यस्य यन्नास्ति तदेव सः वृणोति। इदं रूपकं केवलं हास्यार्थम् एव भवन्तं बाधते यदि क्षम्यताम्। मम नाम संगीता। मम नाम काजल। मम नाम लक्ष्मीनारायण मैसेकर। मम नाम सुन्दरी। मम नाम मनीषा। मम नाम पद्मप्रिया। मम नाम शिवराज।